ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಬುಧವಾರ ಬುಧಗ್ರಹದ ದಿನ. ಬುಧಗ್ರಹದ ಅಧಿಪತಿ ದೇವರು ವಿಷ್ಣು ದೇವರು. ಹಾಗಾಗಿ ಬುಧವಾರ ವಿಷ್ಣು ದೇವರು ಅಥವಾ ಅವರ ಅವತಾರಗಳನ್ನು ಆರಾಧಿಸಲಿಕ್ಕೆ ಪ್ರಶಸ್ತವಾದ ದಿನ. ಇವತ್ತು ನಾವು ನರಸಿಂಹದೇವರ ಒಂದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಅಪರೂಪಕ್ಕೆ ಸಿಗುವ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಮಂತ್ರ ಮತ್ತು ಅದರ ಅರ್ಥ ತಿಳ್ಕೊಳ್ಳುವ ಮುಂಚೆ ಒಂದು ಸ್ವಯಂಭೂ ನರಸಿಂಹದೇವರ ದೇವಾಲಯದ ಬಗ್ಗೆ ಹೇಳ್ತೇನೆ. ಈ ದೇವಾಲಯಕ್ಕೆ ಭೇಟಿ ಕೊಟ್ರೆ ಭಕ್ತರ ಎಲ್ಲಾ ಆಸೆ ಈಡೇರ್ತದೆ ಅನ್ನುವ ನಂಬಿಕೆ ಇದೆ. ಇಲ್ಲಿ ಸಾಕ್ಷಾತ್ ನರಸಿಂಹದೇವರೇ ನೆಲೆಸಿದ್ದಾರೆ. ಈ ದೇವಸ್ಥಾನದ ಕಥೆ ಏನಂದ್ರೆ, ನರಸಿಂಹದೇವರು ಹಿರಣ್ಯಕಶ್ಯಪುವನ್ನು ಸಂಹರಿಸಿದ ನಂತರ ಜಲಾಸುರ ಅನ್ನುವ ರಾಕ್ಷಸನನ್ನು ಸಂಹರಿಸಲಿಕ್ಕೆ ಹೋದ್ರು. ಈ ಜಲಾಸುರ ಶಿವದೇವರ ಭಕ್ತನಾಗಿದ್ದ. ಅವನು ಒಂದು ಗುಹೆಯ ಒಳಗೆ ಶಿವದೇವರಿಗೆ ಪೂಜೆ ಮಾಡ್ತಿದ್ದ. ನರಸಿಂಹದೇವರು ಜಲಾಸುರ ಇದ್ದ ಜಾಗಕ್ಕೆ ಹೋಗಿ ಅವನನ್ನು ಸಂಹರಿಸಿದ ನಂತರ ಶಿವಲಿಂಗವನ್ನು ತಲುಪುವುದಕ್ಕೋಸ್ಕರ ನೀರಿನ ರೂಪ ತಗೊಂಡು ಶಿವಲಿಂಗದ ಕಡೆಗೆ ಹರಿದು ಶಿವಲಿಂಗವನ್ನು ತಲುಪಿದ್ರು. ಈಗಲೂ ಈ ದೇವಾಲಯದಲ್ಲಿ ಶಿವಲಿಂಗ ಹಾಗೂ ಸ್ವಯಂಭೂ ನರಸಿಂಹದೇವರ ಮೂರ್ತಿ ಇದೆ ಮತ್ತು ಈ ದೇವಾಲಯದಲ್ಲಿ ದೇವರ ದರ್ಶನ ಪಡೆಯುವುದಕ್ಕೋಸ್ಕರ ಗುಹೆಯೊಳಗೆ 300 ಫೀಟ್ ವರೆಗೆ ನೀರಿನಲ್ಲಿ ನಡ್ಕೊಂಡು ಹೋಗಬೇಕು. ಈ ರೀತಿಯ ದೇವಾಲಯ ಬೇರೆ ಎಲ್ಲೂ ಸಿಗುವುದಿಲ್ಲ. ಈ ಸ್ವಯಂಭೂ ನರಸಿಂಹದೇವರ ದೇವಾಲಯ ಕರ್ನಾಟಕದ ಬೀದರಲ್ಲಿದೆ. ಈ ದೇವಾಲಯದ ಹೆಸರು ಝರಣಿ ನರಸಿಂಹ ದೇವಾಲಯ. ಇವತ್ತು ನಾವು ಕೇಳ್ತಿರುವ ನರಸಿಂಹದೇವರ ಮಂತ್ರ ಅತ್ಯಂತ ವಿಶೇಷವಾದದ್ದು ಹಾಗೂ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು. ಇದು ಅಪರೂಪಕ್ಕೆ ಸಿಗುವ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಶಿವದೇವರ ಹಾಗೂ ನರಸಿಂಹದೇವರ ಆಶೀರ್ವಾದ ಸಿಗ್ತದೆ. ಉಗ್ರ ಪಾತಕಗಳು ನಾಶವಾಗ್ತವೆ. ಅಂದ್ರೆ ಎಷ್ಟೇ ದೊಡ್ಡ ಕಷ್ಟ ಅಥವಾ ಸಮಸ್ಯೆ ಇದ್ರೂ ಅದು ನಾಶವಾಗ್ತದೆ. ನಿರಂತರವಾಗಿ ಈ ಮಂತ್ರವನ್ನು ನರಸಿಂಹದೇವರಿಗೆ ಶರಣಾಗತರಾಗಿ ಕೇಳ್ತಾ ಇದ್ರೆ ಅಂಥವರ ಎಲ್ಲ ಆಸೆ ಈಡೇರ್ತದೆ. ಜೊತೆಗೆ ಸಂಕಟದಿಂದ ರಕ್ಷಣೆ ಹಾಗೂ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ಮುಕ್ತಿ ಕೂಡ ಸಿಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಈ ಅಮಾವಾಸ್ಯೆಯ ಹೆಸರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ, ಮಾರ್ಗಶಿರ ಅಮಾವಾಸ್ಯೆ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮಮತಾ ಗೌಡ. ಮಮತಾ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ನರಸಿಂಹದೇವರ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ ನರ, ಬಿ ನೃಕೇಸರಿ, ಸಿ ಸಿಂಹ, ಡಿ ಶರಭ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಅತ್ಯಂತ ಭಕ್ತಿ ಮತ್ತು ಶ್ರದ್ಧೆಯಿಂದ ಈ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ನರಸಿಂಹಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನ ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ರಾಮ ಸತ್ಕವಿ ಪ್ರಣೀತಮೇತದಷ್ಟಕಾ ಶಿವಂ ದೇವಸಾರ ಸಂಗ್ರಹಂ ಮಹೋಗ್ರಪಾತಕಾಂತಕಂ ಜಲ್ಪಿತಾಂ ನಿರಂತರಂ ಸಮಸ್ತಕಾಮಪೂರಕಂ ಸಿಂಹಶೈಲಮಂದಿರಂ ನೃಸಿಂಹದೇವಮಾಶ್ರಯೇ. ರಾಮಸತ್ಕವಿ ಪ್ರಣೀತಮೇತದಷ್ಟಕಾ ಶಿವಂ ದೇವಸಾರ ಸಂಗ್ರಹಂ ಮಹೋಗ್ರಪಾತಕಾಂತಕಂ ಜಲ್ಪಿತಾಂ ನಿರಂತರಂ ಸಮಸ್ತಕಾಮಪೂರಕಂ ಸಿಂಹಶೈಲಮಂದಿರಂ ನೃಸಿಂಹದೇವಮಾಶ್ರಯೇ. ರಾಮಸತ್ಕವಿ ಪ್ರಣೀತಮೇತದಷ್ಟಕಾ ಶಿವಂ ದೇವಸಾರ ಸಂಗ್ರಹಂ ಮಹೋಗ್ರಪಾತಕಾಂತಕಂ ಜಲ್ಪಿತಾಂ ನಿರಂತರಂ ಸಮಸ್ತಕಾಮಪೂರಕಂ ಸಿಂಹಶೈಲಮಂದಿರಂ ನೃಸಿಂಹದೇವಮಾಶ್ರಯೇ. ರಾಮಸತ್ಕವಿ ಪ್ರಣೀತಮೇತದಷ್ಟಕಾ ಶಿವಂ ದೇವಸಾರ ಸಂಗ್ರಹಂ ಮಹೋಗ್ರಪಾತಕಾಂತಕಂ ಜಲ್ಪಿತಾಂ ನಿರಂತರಂ ಸಮಸ್ತಕಾಮಪೂರಕಂ ಸಿಂಹಶೈಲಮಂದಿರಂ ನೃಸಿಂಹದೇವಮಾಶ್ರಯೇ. ರಾಮಸತ್ಕವಿ ಪ್ರಣೀತಮೇತದಷ್ಟಕಾ ಶಿವಂ ದೇವಸಾರ ಸಂಗ್ರಹಂ ಮಹೋಗ್ರಪಾತಕಾಂತಕಂ ಜಲ್ಪಿತಾಂ ನಿರಂತರಂ ಸಮಸ್ತಕಾಮಪೂರಕಂ ಸಿಂಹಶೈಲಮಂದಿರಂ ನೃಸಿಂಹದೇವಮಾಶ್ರಯೇ. ರಾಮಸತ್ಕವಿ ಪ್ರಣೀತಮೇತದಷ್ಟಕಾ ಶಿವಂ ದೇವಸಾರ ಸಂಗ್ರಹಂ ಮಹೋಗ್ರಪಾತಕಾಂತಕಂ ಜಲ್ಪಿತಾಂ ನಿರಂತರಂ ಸಮಸ್ತಕಾಮಪೂರಕಂ ಸಿಂಹಶೈಲಮಂದಿರಂ ನೃಸಿಂಹದೇವಮಾಶ್ರಯೇ. ರಾಮಸತ್ಕವಿ ಪ್ರಣೀತಮೇತದಷ್ಟಕಾ ಶಿವಂ. देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। तामसत्कविप्रणीतमेतदष्टकाशिवं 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 देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं। सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टकाशिवं देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं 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 सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टकाशिवं देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं। सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टकाशिवं। देवसारसङ्ग्रहं महोग्रपातकान्तकं। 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 जल्पितां निरन्तरं समस्तकामपूरकं। सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टकाशिवं। देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टकाशिवं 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 देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। तामसत्कविप्रणीतमेतदष्टकाशिवं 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 देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं। सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टकाशिवं देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं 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 सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टकाशिवं देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं। सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। रामसत्कविप्रणीतमेतदष्टका शिवं देवसारसङ्ग्रहं महोग्रपातकान्तकं। जल्पितां निरन्तरं समस्तकामपूरकं। सिंहशैलमन्दिरं नृसिंहदेवमाश्रये। ಧನ್ಯವಾದಗಳು.